श्रीगणेशाय नमः। ईश्वरं शरणं यामि क्रोध मोहादिपीडितः अनाथं पतितं दीनं पाहि मां परमेश्वर। प्रभुस्त्वं जगतां स्वामिन् वश्यं सर्वं तवास्ति च अहमज्ञो विमूढोऽस्मि त्वां न जानामि हे प्रभो। ब्रह्मा त्वं च तथा विष्णुस्त्वमेव च महेश्वरः तव तत्त्वं न जानामि पाहि मां परमेश्वर। त्वं पिता त्वं च मे माता त्वं बन्धुकरुणानिधे त्वां विना न हि चान्योऽस्ति मम दुःस्वविनाशकः। अन्तकाले त्वमेवासि मम दुःखविनाशकः तस्माद् वै शरणोऽहं ते रक्ष मां हे जगत्पते। पिता पुत्रादयः सर्वे संसारे सुखभागिनः विपत्तौ परिजातायां कोऽपि वार्तां च पृच्छति। कामक्रोधादिभिर्युक्तो लोभमोहादिकैरपि तान् विनश्यात्मनो वैरीन् पाहि मां परमेश्वरः। अनेके रक्षिता पूर्वं भवता दुःखपीडिताः क्व गता ते दयाचाद्य पाहि मां हे जगत्पते। न त्वां विना कश्चिदस्ति संसारे मम रक्षकः शरणं त्वां प्रपन्नोऽहं त्राहि मां परमेश्वर। ईश्वर प्रार्थनास्तोत्रं योगानन्देन निर्मितं यः पठेत् भक्तिसंयुक्तः तस्यैष सम्प्रसीदति। श्रीगणेशाय नमः। ईश्वरं शरणं यामि क्रोध मोहादिपीडितः अनाथं पतितं दीनं पाहि मां परमेश्वर। प्रभुस्त्वं जगतां स्वामिन् वश्यं सर्वं तवास्ति च अहमज्ञो विमूढोऽस्मि त्वां न जानामि हे प्रभो। ब्रह्मा त्वं च तथा विष्णुस्त्वमेव च महेश्वरः तव तत्त्वं न जानामि पाहि मां परमेश्वर। त्वं पिता त्वं च मे माता त्वं बन्धुकरुणानिधे त्वां विना न हि चान्योऽस्ति मम दुःस्वविनाशकः। अन्तकाले त्वमेवासि मम दुःखविनाशकः तस्माद् वै शरणोऽहं ते रक्ष मां हे जगत्पते। पिता पुत्रादयः सर्वे संसारे सुखभागिनः विपत्तौ परिजातायां कोऽपि वार्तां च पृच्छति। कामक्रोधादिभिर्युक्तो लोभमोहादिकैरपि तान् विनश्यात्मनो वैरीन् पाहि मां परमेश्वरः। अनेके रक्षिता पूर्वं भवता दुःखपीडिताः क्व गता ते दयाचाद्य पाहि मां हे जगत्पते। न त्वां विना कश्चिदस्ति संसारे मम रक्षकः
शरणं त्वां प्रपन्नोऽहं त्राहि मां परमेश्वर। ईश्वर प्रार्थनास्तोत्रं योगानन्देन निर्मितं यः पठेत् भक्तिसंयुक्तः तस्यैष सम्प्रसीदति। श्रीगणेशाय नमः। ईश्वरं शरणं यामि क्रोध मोहादिपीडितः अनाथं पतितं दीनं पाहि मां परमेश्वर। प्रभुस्त्वं जगतां स्वामिन् वश्यं सर्वं तवास्ति च अहमज्ञो विमूढोऽस्मि त्वां न जानामि हे प्रभो। ब्रह्मा त्वं च तथा विष्णुस्त्वमेव च महेश्वरः तव तत्त्वं न जानामि पाहि मां परमेश्वर। त्वं पिता त्वं च मे माता त्वं बन्धुकरुणानिधे त्वां विना न हि चान्योऽस्ति मम दुःस्वविनाशकः। अन्तकाले त्वमेवासि मम दुःखविनाशकः तस्माद् वै शरणोऽहं ते रक्ष मां हे जगत्पते। पिता पुत्रादयः सर्वे संसारे सुखभागिनः विपत्तौ परिजातायां कोऽपि वार्तां च पृच्छति। कामक्रोधादिभिर्युक्तो लोभमोहादिकैरपि तान् विनश्यात्मनो वैरीन् पाहि मां परमेश्वरः। अनेके रक्षिता पूर्वं भवता दुःखपीडिताः क्व गता ते दयाचाद्य पाहि मां हे जगत्पते। न त्वां विना कश्चिदस्ति संसारे मम रक्षकः शरणं त्वां प्रपन्नोऽहं त्राहि मां परमेश्वर। ईश्वर प्रार्थनास्तोत्रं योगानन्देन निर्मितं यः पठेत् भक्तिसंयुक्तः तस्यैष सम्प्रसीदति। श्रीगणेशाय नमः। ईश्वरं शरणं यामि क्रोध मोहादिपीडितः अनाथं पतितं दीनं पाहि मां परमेश्वर। प्रभुस्त्वं जगतां स्वामिन् वश्यं सर्वं तवास्ति च अहमज्ञो विमूढोऽस्मि त्वां न जानामि हे प्रभो। ब्रह्मा त्वं च तथा विष्णुस्त्वमेव च महेश्वरः तव तत्त्वं न जानामि पाहि मां परमेश्वर। त्वं पिता त्वं च मे माता त्वं बन्धुकरुणानिधे त्वां विना न हि चान्योऽस्ति मम दुःस्वविनाशकः। अन्तकाले त्वमेवासि मम दुःखविनाशकः तस्माद् वै शरणोऽहं ते रक्ष मां हे जगत्पते। पिता पुत्रादयः सर्वे संसारे सुखभागिनः विपत्तौ परिजातायां कोऽपि वार्तां च पृच्छति। कामक्रोधादिभिर्युक्तो लोभमोहादिकैरपि
तान् विनश्यात्मनो वैरीन् पाहि मां परमेश्वरः। अनेके रक्षिता पूर्वं भवता दुःखपीडिताः त्वगता ते दयाचाद्य पाहि मां हे जगत्पते। न त्वां विना कश्चिदस्ति संसारे मम रक्षकः शरणं त्वां प्रपन्नोऽहं त्राहि मां परमेश्वर। ईश्वरप्रार्थनास्तोत्रं योगानन्देन निर्मितं यः पठेत् भक्तिसंयुक्तः तस्यैष सम्प्रसीदति। इति श्रीयोगानन्दतीर्थविरचितम् ईश्वरप्रार्थनास्तोत्रं सम्पूर्णम्।